कटाक्षशतकम् मोहान्धकार निवहं विनिहन्तु मीडे मोहान्धकार निवहं विनिहन्तु मीडे मोकात्मनामपि महाकविता वदन्यान् मूकात्मनामपि महाकविता वदन्यान् श्रीकाञ्चिदेशशिशिरि कृतिजागरूकान् करुणावलोकान् एकाम्रनाथ तरुणी करुणावलोकान् मातर्जयन्ति ममता मातर्जयन्ति ममता ग्रह मोक्षणानि माहेन्द्रनीलरुचिशिक्षणदक्षिणानि माहेन्द्रनीलरुचिशिक्षणदक्षिणानि कामाक्षि कल्पितजगत्रयरक्षणानि कामाक्षि कल्पितजगत्रयरक्षणानि त्वद्वीक्षणानि वरदा न वि त्वद्वीक्षणानि वरदा न विचक्षणानि अनङ्गतन्त्रविधिदर्शितकौशलानां अनङ्गतन्त्रविधिदर्शितकौशलानामानन्दमन्द परिघूर्णितमन्धराणाम् आनन्दमन्द परिघूर्णितमन्धराणां तारल्यमम्बतवताडितकर्णसीम्नां कामाक्षि निरीक्षणानां कामाक्षि निरीक्षणानां कल्लोलितेन करुणारसवेल्लितेन कल्लोलितेन करुणारसवेल्लितेन कल्माशितेन कमनीय कल्माशितेन कल्माषितेन मामञ्चितेन तव किञ्चन कुञ्चितेन मामञ्चितेन तव किञ्चन कुञ्चितेन कामाक्षितेन शिशिरी कुरुवीक्षितेन कामाक्षितेन शिशिरी कुरुवीक्षितेन गतवती मुहुरर्जुनस्य साहाय्यकं गतवती मुहुरर्जुनस्य मन्दस्मितस्य परितोषितभिमचेता मन्दस्मितस्य परितोषितभिमचेता कामाक्षि पाण्डव च मुरिवतावकीना कामाक्षिपाण्डवच्चमुरिवतावकिना कर्णान्तिकं चलति हन्त कटाक्षलक्ष्मीः कर्णान्तिकं चलति हन्त कटाक्षलक्ष्मीः अस्तं क्षणान् नयतु मे परितापसूर्यम् अस्तं क्षणान् नयतु मे परितापसूर्य प्रकाशम् प्रकाशं मानन्दचन्द्रमसमानयतां प्रकाशम् कालान्धकारसुषमां कलयन् दिगन्ते कालान्धकारसुषमां कलयन् दिगं ते कामाक्षि कोमलकटाक्ष निसागमस्ते कामाक्षि कोमलकटाक्ष निसागमस्ते ताटङ्कमौक्तिकरुचां कुरदन्तकान्तिः टङ्कमौक्तिकरुचाङ्कुरदन्तकान्तिः कारुण्यहस्तिपसिखामणिनाधिरूढः कारुण्यहस्तिपसिखामणिनाधिरूढः उन्मूलयत्वशुभपादपमस्मदीयम् उन्मूलयत्वशुभपादपमस्मदीयम् कामाक्षितावककटाक्षा मतं गजेन्द्रः कामाक्षितावककटाक्ष मतं गजेन्द्रः छायाभरेण जगतां परितापहारी छायाभरेण जगतां परितापहारी ताटं करत्नमणितल्लजपल्लवश्रीः ताटं करत्नमणितल्लजपल्लवश्रीः मणितल्लजपल्लवश्रीः कारुण्यनाम विकिरन् मकरं दजालम् कारुण्यनाम विकिरन् मकरं का सुरद्रुमस्ते कामाक्षि कटाक्षा का सुरद्रुमस्ते सूर्याश्रयप्रणयिनी मणिकुण्डलांशु सूर्याश्रयप्रणयिनि मणिकुण्डलांशु लौहित्यकोकनदकाननमाननीया लौहित्यकोकनदकाननमाननीया यान्ति तव स्मर कान्तिसिन्धुं यान्ति तव स्मर हरान न कान्ति सिन्धुं कामाक्षिराजतिकटाक्ष कलिन्दकन्या कामाक्षिराजतिकटाक्ष कळिन्दकन्या प्राप्नोति यं सुकृतिनं तव पक्षपातात् प्राप्नोति यं सुकृतिनं तव पक्षपातात् कामाक्षिवीक्षणविलासकलापुरं ध्री कामाक्षिवीक्षणविलासकलापुरं ध्री सद्यस्तमेव किल मुक्तिवधूर्वृणीते सद्यस्तमेव किल मुक्तिवधूर्वृणीते तस्मान् नितान्तमनयोृदमैकमत्यं तस्मान् हृदमैकमत्यम् यान्ति सदैव मरुतामनुकूलभावं यान्ति सदैव मरुतामनुकूलभावं भ्रूवल्लिशक्रधनुरुल्लसितारसार्द्रा भ्रूवल्लिशक्रधनुरुल्लसितारसार्द्रा कामाक्षि कौतुकतरङ्गितनीलकण्ठ कामाक्षि कौतुक तरङ्गितनीलकण्ठ कादम्बिनीव तव भाति कटाक्षमाला कादम्बिनीव तव भाति कटाक्षमाला गङ्गाम्भसिस्मितमयेतपनात्मजेव गङ्गाम्भसिस्मितमयेतपनात्मजेव गङ्गाधरोरसि नवोत्पलमालिकेव गङ्गाधरोरसि नवोत्पलमालिकेव वक्त्रप्रभासरसि सैवलमण्डलीव वक्त्रप्रभा वक्त्रप्रभासरसि सैवलमण्डली वा कामाक्षि राजति कटाक्ष रुचिच्छटा ते ते संस्कारतः किमपि कन्दलितान् रसज्ञा संस्कारतः किमपि कन्दलितान् रसज्ञा केदारसिंनि सुधियामुपभोगयोग्यान् केदारसिंनि सुधियामुपभोगयोज्ञान् कल्याणसूक्तिलहरी कलमां कुरान्नः कल्याणसूक्तिलहरी कलमां कुरान्नः कामाक्षि कन्दलयतु त्वदपाङ्गमेघः कामाक्षि कन्दलयतु त्वदपाङ्गमेघः चाञ्चल्यमेव नियतं कलयन् प्रकृत्या चाञ्चल्यमेव नियतं कलयन् प्रकृत्य मालिन्यभूस्रुतिपथाक्रमजागरूकः मालिन्यभूस्रुतिपथाक्रमजागरूकः कैवल्यमेव किमु कल्पयते नतानां कैवल्यमेव किमु कल्पयते नतानां कामाक्षिचित्रमपि ते करुणाकटाक्षः का कामाक्षिचित्रमपि ते करुणाकटाक्षः सञ्जीवने जननिचोतशिलिमुखस्य सञ्जीवने जननिचोतशिलीमुखस्य संमोहने शशि किशोरकशेखरस्य सम्मोहने शशि किशोरकशेखरस्य संस्तंभने च ममताग्रह चेष्टितस्य संस्तंभने च ममताग्रह चेष्टितस्य कामाक्षिवीक्षणकला परमौषधं ते कामाक्षिवीक्षणकला परमौषधं ते कामद्रुहो हृदययन्त्र न जागरूका कामद्रुगो कामाक्षि चञ्चलदृगं चलमे ते कामाक्षि चलदृगं चल मेखला ते आश्चर्यमम्ब भजतां झटिते स्वकीया आश्चर्यमम्ब भजतां झटिति स्वकीया सम्पर्क एव विधुनोति समस्तबन्धान् सम्पर्क एव विधुनोति समस्तबन्धान् नीलोऽपि रागमधिकं जनयन् पुरारे नीलोऽपि रागमधिकं जनयन् पुरारेर्लोलोऽपि भक्तिमधिकां द्रढयन् लोलोऽपि भक्तिमधिकां द्रढयन्नराणां वक्रोऽपि देवि नमतां समतां वितन्वन् वक्रोऽपि देवि नमतां समतां वितन्वन् कामाक्षि नृत्य तुमयि त्वदपाङ्गपातः कामाक्षि नृत्य तुमयि त्वदपाङ्गपातः कुण्ठीकरोतु विपदं मम कुञ्चितभ्रु कुण्ठीकरोतु विपदं मम कुञ्चितभ्रु चापां श्रितविदेह भवानुरागः चापां श्रितविदेह भवानुरागः रक्षोपकारमनिषम् जनयन् जगत्यां रक्षोपकार जनयन् जगत्याम् कामाक्षि रामते करुणाकटाक्षः का कामाक्षि रामयिव ते करुणाकटाक्षः श्रीकामकोटिशिवलोचनशोषितस्य श्रीकामकोटिशिवलोचनशोषितस्य श्रृङ्गारबीजविभवस्य पुनः प्ररोहे श्रृङ्गारबीजविभवस्य पुनः प्ररोहे प्रेमाम्भसार्द्रमचिरात् प्रचुरेण शङ्के प्रेमाम्भसार्द्रमचिरात् प्रचुरेण शङ्के केदारमम्ब तव केवल दृष्टिपातं केदारमम्ब तव केवल दृष्टिपातम् माहात्म्यसेवधिरसौ तव दुर्विलङ्घ्या माहात्म्यशेवधिरसौ तव दुर्विलङ्घ्या संसारविन्ध्यगिरिकुण्ठनकेलिचुञ्चुः संसारविन्ध्यगिरिकुण्ठनकेलिचुञ्चुः धैर्याम्बुधिं पशुपतेश्चुलुकी करोति धैर्याम्बुधिं पशुपतेश्चुलुकी करोति कामाक्षि वीक्षण विजृम्भण कुम्भजन्मा कामाक्षि वीक्षण विजृम्भण कुम्भजन्मा पीयूषवर्ष शिशिरास्फुटदुत्पलश्री पीयूषवर्ष शिशिरास्फुटदुत्पलश्री मैत्रीनिसर्ग मधुराकृततारकाप्तिः मैत्रीनिसर्ग मधुराकृत तारकाप्तिः कामाक्षि संश्रितवती व पुरष्टमूर्ते कामाक्षि संश्रितवती व पुरष्टमूर्तेर्ज्योत्स्नायते भगवती त्वदपाङ्गमाला ज्योत्स्नायते भगवती त्वदपाङ्गमाला अम्बस्मरप्रतिभटस्य स्मरप्रतिभटस्य वपुर्मनोज्ञा अम्ब स्मरप्रतिभटस्य वपुर्मनोज्ञा मम्भोजकानमिवाञ्छितकण्टकाभम् मम्भोजकानमिवाञ्छितकण्टकाभं भृङ्गीवचुम्बति सदैव स पक्षपात भृङ्गीवचुम्बति सदैव स कामाक्षि कोमलरुचि स्त्वदपाङ्गमाला कामाक्षि कोमलरुचि स्त्वदपाङ्गमाला केशप्रभापटलनीलवितानजाले केशप्रभापटलनीलवितानजाले केशप्रभापटल नीलवितानजाले कामाक्षिकुण्डलमणिच्छविदीपशोभे कामाक्षिकुण्डलमणिच्छविदीपशोभे शङ्के कटाक्षरुचिरङ्गतले कृप कृपाख्या शङ्के कटाक्षरुचिरङ्गतले कृपाख्या शैलूषिकी नटति शङ्करवल्लभेते शैलूषिकी नटति शङ्करवल्लभेते

चिरान्मयि कामकोटि मक्षिप्ररोगमचिरान्मयि कामकोटि मन्दाक्षराग तरलीकृति पारतन्त्र्यात् मन्दाक्षराग तरलीकृति पारतन्त्र्यात् कामाक्षि मन्धर तरां कामाक्षि मन्धरतरां त्वदपाङ्गडोलाम् आरुह्य मन्दमतिकौतु कषालिचक्षुः आरुह्य मन्दमतिकौतुकषालिचक्षुरानन्दमेतिमुहुरर्ध शशाङ्कमौळेः आनन्दमेति मुहुरर्ध शशाङ्कमौळेः